अनन्तरं क्रमः अस्ति अस्माकम् अध्यक्षीय उद्बोधनस्य। अहं निवेदयामि अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य निदेशकानाम् उद्बोधनं प्रोफेसर वाईएस रमेश महोदयान् प्रार्थये। अस्माकं प्रोफेसर वाईएस रमेश महोदय अत्र आगत्य अन्तर्जालपुटस्य लोकार्पणं यदा अभवत् एतदर्थम् अस्माकं डाक्टर् गङ्गाधर कटि महोदयानाम् अनन्तरम् अहं निवेदयामि प्रार्थये अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य निदेशकाः प्रोफेसर वाईएस रमेश महोदयाः अस्माकं मार्गदर्शनं कुर्वन्ति। वागीशाद्यासु मनसः सर्वार्थानाम् उपक्रमे यं नत्वा कृतकृत्यास्यु तं नमामि गजाननं। महतः प्रमोदस्य अयं मुहूर्तः। अस्मिन् शुभे मुहूर्ते विश्वविद्यालयस्य मान्याः कुलपतयः, कुलसचिवः, शैक्षिक अधिष्ठाता, अन्ये च मुख्यालयस्थाः शिक्षाविदः अत्र उपस्थिताः सन्ति। एतदतिरिच्य अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र उपस्थिताः सन्ति आचार्य सलूजावर्याः। अस्य दिवसस्य इदं महत्त्वम् अस्ति। अस्माकं विश्वविद्यालयस्य पुनः ग्रीक लैटिन भाषयोः विद्वत् वरेण्यानाम् अत्र समूहे नवचैतन्यायतन संस्थायाः यः निदेशकः, यः वैस् प्रेसिडेंट, अनयोः सर्वे द्वयोरपि समक्षे अस्माकं विश्वविद्यालयस्य संस्कृतं, ग्रीक, लैटिन एतासां तिसॄणामपि भाषाणाम् अनुबन्धाय अत्र हस्ताक्षरं विहितम्। एतदस्माकं विश्वविद्यालयस्य तत्रापि जयपुर परिसरस्य महत् सौभाग्यमस्ति। अस्मिन् सत्रे अस्माकं शिक्षाशास्त्र विद्याशाखायाः परतया शिक्षाशास्त्र विद्यास्थानस्य दशा दिशा च इति या विचारगोष्ठी अस्माभिः आयोजिता, तस्याः आयोजनायाः पृष्ठतः आचार्याणां कुलपतीनाम् एव मार्गदर्शनम् आसीत् अस्ति। किञ्च अस्माकं ये आचार्याः सुदेश कुमार शर्माणाः सन्ति, तेषाम् अत्र गौरवमय उपस्थितिं कामयमानाः वयम् इमां गोष्ठीम् आयोजितवन्तः इति यथा अस्माकं कुलगुरूणां मुखादेव वयं ज्ञातवन्तः एव। दशा दिशा इति यदा वयं विचारं कुर्मः, आचार्य सुदेश कुमार शर्मा वर्याणाम्, आचार्य सलूजा वर्याणाम्, आचार्य वर्खेडी वर्याणां च मुखारविन्दात् या दशा वर्णनं, या दिशा निर्देशनं च अत्र अस्माभिः ज्ञातं, तद् अस्माभिः अवश्यम् अनुपालनीयं भवति। इतोपि बहु चर्चनीयमस्ति। अग्रिमसत्रे तत्र चर्चायाम् अनेके शिक्षाविदः अत्र भागं ग्रहीष्यन्ति। इदा मञ्चस्थाः कुलसचिवः, अनन्तरं शैक्षिक अधिष्ठाता अपि तत्र वक्तृत्वेन आहूताः एव वयं। तेपि तस्मिन् सत्रे स्वमतम् उपस्थापयिष्यन्ति। 15,200 एव अस्माकं शिक्षाक्षेत्रे विशिष्य शिक्षाशास्त्र विद्यास्थानस्य दशा परिवर्तिता अभवत्। एकवर्षकालिक बीएड आसीत् शिक्षाशास्त्रं, तदा आरभ्य वर्षद्वयस्य पाठ्यक्रमः नूतनः सम्प्राप्तः। तस्मिन्नपि काले अस्माकं विश्वविद्यालयस्य तत्कालीन कुलपतीनाम् अन्येषां च मार्गदर्शने, आचार्य सलूजावर्याणां, सुदेशवर्याणां च मार्गदर्शने वयं बहुविध परिवर्तनं चिन्तितवन्तः, बहुवर्तनम् आनीतवन्तः। इदानीं यदा नूतन राष्ट्रीय शिक्षा नीति आगता, तदा आरभ्य सर्वा दिशा एव परिवर्तिता अभवत्। हाईटेक इति यः कार्यक्रमः अस्माकं विश्वविद्यालये सम्प्राप्तः, तस्य कार्यक्रमस्य बलेन
शिक्षकस्य भूमिका शिक्षकत्वस्वरूपं परिवर्तितमस्ति। यथा आचार्य वर्केडिवर्याः अस्माकं कुलगुरवः उक्तवन्तः, शिक्षाशास्त्रं शास्त्रशिक्षा च न पृथक् करणीयम्। ऐटेप् शिक्षायाः सङ्गमः अत्र अस्माभिः अनुभवनीयः। किं बोधनीयं, कथं बोधनीयम् इति शिक्षाशास्त्रसम्बन्धः अस्माभिः सर्वैरपि अनुभूय तदनुगुणम् अस्माभिः अग्रे गमनीयं, तदर्थं चिन्तनं विचारः करणीयः इति। पुनः तेषाम् अत्र चिन्तन दिशानिर्देशनमासीत्। प्राब्लम् साल्विङ्ग्, टीम् वर्क् मेथड् कथं स्यात् तद् अस्माकं दृष्टौ इदानीं न स्यात्, अथवा अस्ति चेत् न दृश्यते, अस्पष्टमस्ति चेत् तत् स्पष्टम् आनेतव्यं भवति। तद्दृष्ट्या अस्माकं शिक्षाशास्त्रविद्यास्थानस्य एकेपि अध्यापकाः, प्राध्यापकाः, वर्धिष्णवः आचार्याः सन्ति। ते सर्वेपि सम्भूय एतद्द्वयं यथाशक्ति यथामति अस्माकं विश्वविद्यालये आनेतव्यमस्ति। तद्दिशि अस्माकं प्रयत्नः स्यादिति। अनन्तरम् अस्माकं एकेपि छात्राध्यापकाः सन्ति। इदानीं शिक्षाशास्त्री छात्राध्यापकाः सन्ति, शिक्षाचार्याः सन्ति, पुनः ऐटेप् छात्राध्यापकाः सन्ति। एतेषां सर्वेषामपि छात्राणां व्युत्पत्तिपरीक्षणम् अनिवार्यमस्ति। सा व्युत्पत्तिः वर्धनीया, विकसनीया। इदानीम् इटली देशं गन्तुं यदा ते घोषितवन्तः, छात्राः अत्यन्तं प्रबुदिताः अभूवन्। इटली देशगमनम् एव अस्माकं लक्ष्यं नास्ति। ततः पूर्वं कण्डीशन् अप्लै इति तैः किमपि उक्तमस्ति। येषां मुखे संस्कृतं धारारूपेण अस्ति, सम्भाषणकौशलम् अस्ति, तर्हि ते तादृशाः छात्राः इटली देशं गत्वा लैटिन् ग्रीक् भाषाम् अपि अभ्यस्तुं शक्नुवन्ति, तत्रत्यान् संस्कृतम् अभ्यासयितुं प्रभविष्यन्ति। अतः ये केपि इच्छन्ति अत्र छात्राः, तान् अहं पुनः पुनः प्रार्थये, पुनः पुनः सूचयामि, अवश्यं संस्कृते प्रथमम् अधिकारं स्थापयन्तु, तर्हि आनन्दवर्धनाः भविष्यन्ति। काशीनाथस्य पुत्रः आनन्दवर्धनः अस्माकं सर्वेषामपि आनन्दम् अभ्यवर्धयत्। इदानीं विश्वविद्यालयस्य नाथः वदति, अस्माकं विश्वविद्यालयस्य ये शिष्याः सन्ति, एते सर्वे शिष्याः संस्कृतम् अधीत्य, संस्कृते प्रभुत्वं सम्पाद्य एतेषु विदेशेषु गत्वा, इटली अथवा एतत् देशं गत्वा ग्रीक्, लैटिन् इति श्रेण्यभाषाः याः सन्ति, तासामपि भाषाणाम् अभ्यसनाय अनुवादकरणकुशलाः भवन्तु इति। अतः तस्य विश्वनाथस्य इत्युक्ते विश्वविद्यालयनाथस्य या आकाङ्क्षा अस्ति, तस्याः आकाङ्क्षायाः अपि पूरणाय अस्माभिः सङ्कल्पः करणीयः। एषः अपि एका दिशा एव अस्ति। शिक्षाशास्त्र विद्याशाखायाः अथवा सम्पूर्ण विश्वविद्यालयस्य यानि विद्यास्थानानि सन्ति, तेषु विद्यास्थानेषु ये च अध्यायकाराः सन्ति, तेषाम् अध्येतॄणाम् इयं दिशा अस्माकं गुरुकुलना प्रदर्शिता अस्ति। अस्यां दिशि अस्माभिः बहुदूरं गन्तव्यमस्ति, बहु किञ्चित् करणीयमस्ति। अस्मिन् दिने अस्माकं मञ्चे, अस्मिन् जयपुर परिसरस्य मञ्चे, अस्मिन् भव्ये सभागारे अनुबन्धकार्यक्रमः अपि सुसम्पन्नः। वयम् इतिहासं पाठयन्तः शिक्षाशास्त्रे श्रेष्ठशिक्षाशास्त्रिणः प्लेटो, अरिस्टोटेल् इत्यादीनां सन्दर्भे परिचयमात्रं यच्छन्तः, परन्तु अस्माकम् अद्य सौभाग्यमस्ति, लैटिन् भाषायाः धाराप्रवाहिकं भाषणम् अस्माभिः श्रुतम्। यद्यपि अनुवादमुखेन अवगतं, तथापि लैटिन् भाषायां यदा वदति स्म अस्माकं महोदयः, मिर्गालिया महोदयः, तदानीं सा भाषा अत्यन्तं श्रव्या, कर्णपेया आसीत्। किं वदति तथैव वयं श्रोतुकामाः आस्म। तादृशं माधुर्यं तस्यां भाषायाम् अस्माकं श्रोतुम् अवसरः अस्माभिः लब्धः। एवमेव ग्रीक् भाषायाम्। अतः इदानीं तयोः भाषयोः अथवा ताभ्यां भाषाभ्यां सह संस्कृतस्यापि माधुर्यं यथा तेपि जानीयुः, श्रेण्यभाषाणां सौम्यं
यदस्ति सौन्दर्यं यदस्ति तत् वयम् अस्माकं विश्वविद्यालये परतया ज्ञापयितुं लोकं प्रति नेतुं शक्नुमः। एतत् मैत्रीं भजत इति विश्व सम्मेलने अस्माकं कुलगुरुणा अस्माकम् उद्घाटन समारोहे गीतमासीत्। एकं गीतं मैत्रीं भजत आत्मवदेव परानपि पश्यत इत्यादि। अथैव इदानीं मैत्री सम्पन्ना। एतस्य मैत्री बन्धनस्य वयं रक्षणं कुर्मः। वयं परस्परं वसुदैव कुटुम्बकमिति भावं जनयितुम् अत्र शक्नुमः, आनेतुम्। अतः भावि ये संस्कृत शिक्षकाः सन्ति भविष्यन्ति ते स्वकीयभाषायां प्रभुत्वं, पुनः ग्रीक लैटिन इति वैदेशिक भाषाः श्रेष्ठभाषाः अन्यान्य नूतन भारतीय भाषाणामपि वयं ज्ञानं प्राप्य वयं कस्मादपि नागरिकात् अवराः न स्मः इति ज्ञापयितुं तदा सदा सर्वदा तत्पराः भवामः। एतस्मिन् सन्दर्भे अहम् अस्य परिसरस्य निदेशकपदे आरूढः सन् मम सौभाग्यम् अहम् आत्मानं धन्यं च मन्ये। अस्मिन् दिवसे अस्य सत्रस्य प्रथम सप्ताहे जुलै मासस्य प्रथम सप्ताहे चतुर्थे दिनाङ्के भवतां सर्वेषामपि अत्र सम्मेलनं जातं। बहूनां विदुषाम् अत्र आगमनं जातं, वैदेशिकानाम् अत्र आगमनं जातं, ग्रीक लैटिन भाषयोः श्रवणस्य अवसरः लब्धः। एवं बहुविध कार्यक्रमैः एषः कार्यक्रमः अत्र आयोजितः, इयं गोष्ठी समारब्धा। इदानीम् अन्यः एकः कार्यक्रमः अस्ति। अस्माकम् अस्य परिसरस्य स्टूडियो एकं नूतनम् आचार्याणां कुलगुरूणां निर्देशने आरब्धमस्ति। तस्य उद्घाटन समारोहः अस्ति। स्टूडियो इत्यस्य आङ्ग्लपदवाच्यस्य पदस्य संस्कृतेन कुलगुरुणा एवं परिवर्तितमस्ति प्रतिबिम्बम्। अतः प्रतिबिम्बस्य इदानीं समुद्घाटनं भविष्यति। तस्य समुद्घाटन कार्यक्रमस्यापि अस्मिन् सत्रे, अस्मिन् मासे, अस्मिन् सप्ताहे जायते इति एतत् सौभाग्यम् अस्माकं जयपुरस्य परिसर छात्राणां, परिसरीय अध्यापकानाम्, आचार्याणां, कर्मयोगिनां सर्वेषां च। अतः अहं भूयो भूयः भवतः सर्वानपि अभिनन्द्य, अत्र उपस्थितान् सर्वानपि अभिवन्द्य अहं विरमामि। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।